ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ಇವತ್ತು ಹನುಮ ಜಯಂತಿ. ಈ ದಿನವನ್ನು ಹನುಮಂತ ವ್ರತ ಅಂತ ಕೂಡ ಕರೀತಾರೆ. ಇದು ಒಂದು ಅಪರೂಪದ ಮತ್ತು ವಿಶೇಷ ದಿನ, ಯಾಕಂದ್ರೆ ಇವತ್ತು ಶಿವಯೋಗ ಮತ್ತು ಸಿದ್ಧಿಯೋಗ ಒಟ್ಟಿಗೆ ಬಂದಿದೆ. ಹನುಮಂತ ದೇವರು ಶಿವದೇವರ ಅಂಶದಿಂದ ಹುಟ್ಟಿರುವುದು, ಹಾಗಾಗಿ ಇವತ್ತು ಶಿವಯೋಗ ಬಂದಿರುವುದರಿಂದ ಈ ಹನುಮಂತ ಜಯಂತಿ ತುಂಬ ಶಕ್ತಿಶಾಲಿಯಾದದ್ದು. ಈ ಶಕ್ತಿಶಾಲಿ ದಿನ ನಾನು ಶಿವದೇವರೇ ಹೇಳಿದ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಜಪಿಸಿದ್ದೇನೆ. ಇವತ್ತು ಈ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಂಜೆ ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಎಲ್ಲ ಕೆಲಸದಲ್ಲಿ ಗೆಲುವು ಸಿಗ್ತದೆ, ಸಂಕಟಗಳು ನಾಶವಾಗ್ತವೆ, ದುಷ್ಟಶಕ್ತಿಗಳಿಂದ ರಕ್ಷಣೆ ಸಿಗ್ತದೆ, ಸಮೃದ್ಧಿ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ, ಸರ್ವ ಭಯ ನಾಶವಾಗ್ತದೆ, ಯಾವುದೇ ಸಂಶಯವಿಲ್ಲದೆ ಶೀಘ್ರದಲ್ಲಿ ಮನೋಕಾಮನೆಗಳು ಈಡೇರ್ತವೆ ಮತ್ತು ಸರ್ವ ಪಾಪ ನಾಶವಾಗ್ತದೆ. ಇದು ಸರ್ವ ಉತ್ತಮ ಹನುಮಂತ ಮಂತ್ರ. ಇವತ್ತು ಈ 3 ಕೆಲಸಗಳನ್ನು ತಪ್ಪದೇ ಮಾಡಿ ಹನುಮಂತ ದೇವರ ಅಸೀಮಿತ ಕೃಪೆ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ಮೊದಲನೇದು, ಇವತ್ತು ಹನುಮಂತ ದೇವರ ದೇವಸ್ಥಾನಕ್ಕೆ ಹೋಗಿ ಹಣ್ಣುಕಾಯಿ ಮಾಡಿಸಿ ದೇವರಿಗೆ ಹೂವುಗಳನ್ನು ಮತ್ತು ಹಣ್ಣುಗಳನ್ನು ಅರ್ಪಿಸಿ ಬನ್ನಿ. ಎರಡನೇದು, ದೇವರಿಗೆ ಸಿಂಧೂರವನ್ನು ಹಚ್ಚಿ ಅಥವಾ ಅರ್ಪಿಸಿ ಮತ್ತು ಸ್ವಲ್ಪ ಸಿಂಧೂರವನ್ನು ನೀವು ಕೂಡ ನಿಮ್ಮ ಹಣೆಗೆ ಹಚ್ಕೊಳ್ಳಿ. ಮೂರನೇದು, ಅವಶ್ಯಕತೆ ಇರುವವರಿಗೆ ಇವತ್ತು ಆಹಾರ ಅಥವಾ ಬಟ್ಟೆಯನ್ನು ದಾನ ಮಾಡಿ. ಹೀಗೆ ಮಾಡೋದ್ರಿಂದ ನಾವು ಹನುಮಂತ ದೇವರಿಗೆ ಗೌರವ ಕೊಟ್ಟ ಹಾಗೆ ಆಗ್ತದೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಶಿವದೇವರಿಗೆ ಯಾವ ಸಂಖ್ಯೆ ಪ್ರಿಯವಾದದ್ದು ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ 3. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ವಸಂತಿ ಎನ್. ವಸಂತಿಯವರೇ, ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಇವತ್ತಿನ ತಿಥಿ ಯಾವುದು? ಎ ಏಕಾದಶಿ, ಬಿ ದ್ವಾದಶಿ, ಸಿ ತ್ರಯೋದಶಿ, ಡಿ ಚತುರ್ದಶಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಹನುಮಂತ ಜಯಂತಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಹಂ ಹನುಮತೇ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಶಿಖಾ ನಿಕ್ಷಿಪ್ತವಾಲಾಗ್ರಂ ಮೇರು ಶೈಲಾಗ್ರ ಸಂಸ್ಥಿತಂ ಮೂರ್ತಿತ್ರಯಾತ್ಮಕಂ ಪೀನಂ ಮಹಾವೀರಂ ಮಹಾಹನುಂ ಹನುಮಂತಂ ವಾಯುಪುತ್ರಂ ನಮಾಮಿ ಬ್ರಹ್ಮಚಾರಿಣಂ. ಶಿಖಾ ನಿಕ್ಷಿಪ್ತವಾಲಾಗ್ರಂ ಮೇರು ಶೈಲಾಗ್ರ ಸಂಸ್ಥಿತಂ ಮೂರ್ತಿತ್ರಯಾತ್ಮಕಂ ಪೀನಂ ಮಹಾವೀರಂ ಮಹಾಹನುಂ ಹನುಮಂತಂ ವಾಯುಪುತ್ರಂ ನಮಾಮಿ ಬ್ರಹ್ಮಚಾರಿಣಂ. ಶಿಖಾ ನಿಕ್ಷಿಪ್ತವಾಲಾಗ್ರಂ ಮೇರು ಶೈಲಾಗ್ರ ಸಂಸ್ಥಿತಂ ಮೂರ್ತಿತ್ರಯಾತ್ಮಕಂ ಪೀನಂ ಮಹಾವೀರಂ ಮಹಾಹನುಂ ಹನುಮಂತಂ ವಾಯುಪುತ್ರಂ ನಮಾಮಿ ಬ್ರಹ್ಮಚಾರಿಣಂ. ಶಿಖಾ ನಿಕ್ಷಿಪ್ತವಾಲಾಗ್ರಂ ಮೇರು ಶೈಲಾಗ್ರ ಸಂಸ್ಥಿತಂ ಮೂರ್ತಿತ್ರಯಾತ್ಮಕಂ ಪೀನಂ ಮಹಾವೀರಂ ಮಹಾಹನುಂ ಹನುಮಂತಂ ವಾಯುಪುತ್ರಂ ನಮಾಮಿ ಬ್ರಹ್ಮಚಾರಿಣಂ. ಶಿಖಾ ನಿಕ್ಷಿಪ್ತವಾಲಾಗ್ರಂ ಮೇರು ಶೈಲಾಗ್ರ ಸಂಸ್ಥಿತಂ ಮೂರ್ತಿತ್ರಯಾತ್ಮಕಂ ಪೀನಂ ಮಹಾವೀರಂ ಮಹಾಹನುಂ ಹನುಮಂತಂ ವಾಯುಪುತ್ರಂ ನಮಾಮಿ ಬ್ರಹ್ಮಚಾರಿಣಂ. ಶಿಖಾ ನಿಕ್ಷಿಪ್ತವಾಲಾಗ್ರಂ ಮೇರು ಶೈಲಾಗ್ರ ಸಂಸ್ಥಿತಂ ಮೂರ್ತಿತ್ರಯಾತ್ಮಕಂ ಪೀನಂ ಮಹಾವೀರಂ ಮಹಾಹನುಂ ಹನುಮಂತಂ ವಾಯುಪುತ್ರಂ ನಮಾಮಿ ಬ್ರಹ್ಮಚಾರಿಣಂ. ಶಿಖಾ ನಿಕ್ಷಿಪ್ತವಾಲಾಗ್ರಂ ಮೇರು ಶೈಲಾಗ್ರ ಸಂಸ್ಥಿತಂ ಮೂರ್ತಿತ್ರಯಾತ್ಮಕಂ ಪೀನಂ ಮಹಾವೀರಂ ಮಹಾಹನುಂ ಹನುಮಂತಂ ವಾಯುಪುತ್ರಂ ನಮಾಮಿ ಬ್ರಹ್ಮಚಾರಿಣಂ. ಶಿಖಾ ನಿಕ್ಷಿಪ್ತವಾಲಾಗ್ರಂ ಮೇರು ಶೈಲಾಗ್ರ ಸಂಸ್ಥಿತಂ ಮೂರ್ತಿತ್ರಯಾತ್ಮಕಂ ಪೀನಂ ಮಹಾವೀರಂ ಮಹಾಹನುಂ ಹನುಮಂತಂ ವಾಯುಪುತ್ರಂ ನಮಾಮಿ ಬ್ರಹ್ಮಚಾರಿಣಂ. शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं। मूर्तित्रयात्मकं पीनं महावीरं महाहनुं। हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्। शिखानिक्षिप्तवालाग्रं मेरुशैलाग्रसंस्थितं मूर्तित्रयात्मकं पीनं महावीरं महाहनुं हनुमन्तं वायुपुत्रं नमामि ब्रह्मचारिणम्।